ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुनन्दे कुरुक्षेत्र गङ्गाप्रवासे पुष्पन्ते एतानि पुण्यतीर्थानि देवस्नानकळवन् विष्णोर्विष्णु पुण्यानि भाद्रवकृष्णपक्षे द्वादश्यां च बुधवासरे पुनर्वसुमिथुने श्रीचन्द्रमासि शुभे स्थिते सिंहे श्रीभास्करे चाद्य डिण्डोरी मण्डलान्तरे लोटगाँ इति सद्ग्रामे केशलालगृहे तथा गोलन्त्र गौतम गोत्री कैलासलोचनात्मक दुर्गाप्रसादमासाद्य कनकेश्वरकृपया करिष्येऽहमभिषेकमारत्रिकं च तर्पणं कनकेशबुधेशाभ्यां लटगामेश्वरस्य च ज्योतिषर्मेति दुर्भागा यथा तस्या आपतेर्पुनः मिलनं स्याद् इति कामे अहमत्र अभिषेकं जगन्नाथ परमं च श्रीद्वितीयं च हरिहरः तृतीयो समसुन्दरः विश्वम्भरो पितृपिता जयदासरथी नारायणाश्च चतुर्थात्मकः ईशानश्रीकराभ्यां च माधवो पञ्चमात्मकः कृष्णकैलासवैद्यैश्च गोपीवासुषु षष्ठदः विघ्नेश्वर नरसिंहो श्रीरामभीमसप्तमः उमा श्रीपतिगौरी च महेन्द्रकलुसहितं मनोज प्रसन्नशक्तिश्च अष्टमपुरुषधारकं सजीवास्तु चिरसन्तु सौभाग्यशालिनो पुनः मृताश्च पितृरूपाणां मस्तु वैकुण्ठवसतिः भरद्वादीयगोत्रेण मातृकुलस्य पितर राधाचरण वैदेही वनमालिश्च मुक्तया श्रीगणेशापतिमतिभ्यां वैद्यसुवर्णति प्रियः भरतकृष्णभीमिश्च अर्जुन मधुत्रिलोचनः सुना पद्मावती कुन्तुषा वासन्ती च चञ्चला जगन्नाथ सरस्वती हृषिकेश्वरो मया रजनीकान्त पितॄणां मद्यातृपितॄणामपि महालक्ष्म्या सरस्वत्या चन्द्रमणिश्च रेखया नीलाराष्ट्रहेमादि कमलात्मा सुलोचनाः दण्डपाणि कृपासिन्धुः श्यामसुन्दरवंशजः पितृमातृकुलांसीनां पितॄणां मस्तु वैकुण्ठे चिरवसतिः। श्रीमद् रामायण अयोध्याकाण्डः 48 सर्गः। तेषामेवं विषण्णानां पीडितानामतीव च बाष्पविप्लुतनेत्राणां सशोकानां मुमूर्षया अभिगम्य निवृत्तानां रामं नगरवासिनाम् उद्गतानि वसतानि बभूवुरामनस्विनां स्वं स्वं नीलयमागम्य पुत्रदारी समावृता अश्रूणि मुमुचो सर्वे बाष्पेन पिहितानना न चाहृष्यन् न चामोदन् वाणिजो न प्रसारयन् न चाशोभन्तपन्यानि नापचन् गृहमेदिन नष्टं दृष्ट्वा नाभ्यनन्दन् विपुलं बाधनागम पुत्रं प्रथमजं लब्ध्वा जननीनाप्यनन्दत गृहे गृहे रुदन्तश्च भर्तारं गृहमागतं व्यगर्हयन्त दुःखर्ता वाग्भिस्तोत्रिरिव द्वीपान् किं नो तेषां गृहे कार्यं दारी किं धनेन वा पुत्रीर्वापि सुखैर्वापि येन पश्यन्ति राघवम् एकसत्पुरुषो लोके लक्ष्मणसहसीतया यो नो गच्छति काकुत्स्थं रामं परिचरन् वने। आपणाकृतपुण्यस्था पद्मिन्यश्च सरंसि च येषु जास्यति काकुत्स्थो विगाह्यसलिलं शुचि शोभायिष्यन्ति काकुत्स्था माटव्यो रम्यकानना आपगाश्च महानुपाः सानुमन्तश्च पर्वता काननं वापि शैलं वा यं रामानुगमिष्यति प्रियातिथिमिव प्राप्तं नैनं शक्यन्त्यनर्चितुं विचित्रकुसुमपीडा बहुमञ्जरिधारिणा राघवं दर्शयिष्यन्ति नागाभ्रमरशालिनः अकाले चापि मुख्यानि पुष्पाणि च फलानि च दर्शयिष्यन्त्यनुक्रोशा गिरयो राममागतम् प्रस्रविष्यन्ति तोयानि विमलानि महीधरा विदर्शयन्तु विविधान् भूयश्चित्रां च निर्झरान्। पादपापर्वताग्रेषु रामायिष्यन्ति राघवं यत्र रामो भयं नात्र नास्ति तत्र पराभव। स हि शूरो महाबाहुः पुत्रो दशरथस्य च पुरा भवति नो दुरादनुगच्छाम राघवं पादछाया सुखं भर्तुस्तादृशस्य महात्मनः स हि नाथो जनस्य स गति स परायणं वयं परिचरिष्याम सीतां यूयं च राघवम् इति पौरास्त्रियो भर्तॄन् दुःखार्थस्तदब्रुवन्। युष्माकं राघवरण्ये योगक्षेमं विधास्यति सीता नारीजनस्य योगक्षेमं करिष्यति। को न्वनेन प्रतीतेन सोत्कण्ठिता जनेन च सम्प्रीयेताननुज्ञेन वासेन हृतचेतसा। कैकेय्या यदि चेद्राज्यं स्यादधर्म्यमनाथवत् न हि नो जीवितेनार्थ कुतः पुत्री कुलोधर्मी कुतो धनी यया पुनश्च भर्ता च त्यक्तवैश्वर्यकारणात् कंसा परिहरेदन्यं कैकेयी कुलपांसनी। कैकेय्या न वयं राज्ये भर्तृका हि वसेमहि जीवन्त्या जातु जीवन्त्या पुत्रीरपि शपामहि। या पुत्रं पार्थिवेन्द्रस्य प्रवासयति निर्घृणा कस्तं प्राप्य सुखं जीवेत् अधर्म्यं दुष्टचारिणी। उपद्रुतमिदं सर्वमनालम्बमनायकं कैकेय्यास्तु कृते सर्वं विनाशमुपयास्यति। न हि प्रव्राजिते रामे जीविष्यति महीपति मृते दशरथे व्यक्तं विलोपस्तदनन्तरं ते विषं पिबतालोड्य क्षीणपुण्यासु दुःखिता राघवं वानुगच्छध्वा मा श्रुतिं वापि गच्छत। मिथ्या प्रव्राजितो राम सभार्य सह लक्ष्मण भरते सन्निबद्धा स्म सैनिके पशवो यथा। पूर्णचन्द्राननः श्यामो गूढजत्रूररिन्दमा आजानुबाहुपद्मख्यो। रामो लक्ष्मण पूर्वज पूर्वाभिभाषि मधुरः सत्यवादी महाबल सौम्यश्च सर्वलोकस्य चन्द्रवत्प्रियदर्शन नूनं पुरुषशार्दूलो यत्तमत्तमातङ्गविक्रम शोभायिष्यत्यरण्यनि विचरन् स महारथ। तथा विलपन्त्यस्तु नगरे नागरस्त्रियः चुक्रुशुर्दुःखसन्तप्ता मृत्युरिव भयागम इत्येवं विलपन्तीनां स्त्रीणां भीष्मसुराघवं जगामास्तं दिनकरो रजनी चाभ्यवर्तत। नष्टज्वलनसन्तपा प्रशान्ताध्याय सत्कथं तिमिरेणाभिदीप्तेव सा तदा नगरी बभू। उपशान्ता वाणिकपन्या नष्टहर्षा निराश्रय अयोध्यानगरी चासीन् नष्टतारमिवम्बरम्। तदा स्त्रियो रामनिमित्तमातुरा यथा सुते भ्रातरिवाभिभासिति विलाप्य दीना रुरुदुर्विचेतसा सुतेर्हितासामधिकोऽपि सोऽभवत्। प्रशान्तगीतो शवनृत्यवादना बिभ्रत्सहसा पिहितापणोदया। तदा ह्ययोध्या नगरी बभूव सा महार्णव संख्यपितो दको यथा। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 48 सर्गः। अथ बुद्धेश्वराष्टकम्। गणेशे चास्ति श्री हनुमति मद्भक्तिसुखदा भजामि सञ्च श्रीनरहरिमपि सञ्च मनसा विचिन्त्य श्रीबालाजिनमति सुखपासुखार्थी सुखायैव च सदा बुद्धेषु श्रीसेव्यो विपदि रक्षकसम्भव सदा। पुनश्च श्रीरामस्य चरितममियं च पाठितं पवित्रात्मा कृष्णाय भजति नित्यं च सुखदम्। नृसिंहस्य श्रीसप्तमुखमतिसौख्याय लसितं बुधेषु श्रीसेव्यो विपदि रक्षकस्तं भव सदा। जनान्यत्रैवास्ति स्वयमिति मतिर्मे स्मरति तां यथा गायत्री श्रीसुरनरसुखायैव रक्षितां तथा गङ्गां श्रीपति शिवसकाशेन जनितां बुद्धेषु श्रीसेव्यो विपदि रक्षकस्तं भव सदा। करोमि सार्धङ्गिमपि नमनमद्य अत्र मनसा करोति शङ्पूजं च कनकवती शैव कमला करोति श्रीवाणी मम सुखकरं च ईशकृपया बुद्धेषु श्रीसेव्यो विपदि रक्षकस्तं भव सदा। कथं चात्रैवास्ति स्वयमिति सीता च कृतकृपा कृपास्तीवं तस्याश्च कनककटाख्यैव सुखदा। करोमि श्रीराधा चरणममृता चामपि सदा बुद्धेषु श्रीसेव्यो विपदि रक्षकस्तं भव सदा। कदाचित् रूपं चात्र सुखकरमस्ति शवदनं कदाचित् तद्देव्याश्च कनकमुखादुज्ज्वलवदनं करोति श्रीचम्बा निजशिशुरक्षं च ईषन्दयया। बुद्धेषु श्रीसेभ्यो विपदि रक्षकस्तं भव सदा। महालक्ष्म्याश्चाश्रित्य कनकवतीं चैव मनसा सदा स्मृत्वा अहं चात्र भगवती मत्या दृढतया रक्षित्वा भक्तिश्चाद्य चालितपथि इष्टस्य भजने बुद्धेशो श्रीसेभ्यो विपदि रक्षकस्तं भव सदा। प्रभोश्च श्रीकृष्णस्य जननमतिपुण्यं च सुखदं ममात्रैवाद्यास्त्यात्मा कुशलमिति श्रीशवरदं। पथ्या आसीद्ग्राम आत्मीयजनव अतिस्नेहसुखदं बुद्धेशो श्रीशेभ्यो विपदि रक्षकस्तं भव सदा। दुर्गा प्रसादकृतिदमष्टकं चास्तु सततं सर्वजनहितायैव कनकेशबुदेशय। शुभाशीर्वादरूपेण राजतां चिरसन्मति विश्वजनगणमतिषु च धनजनी चिरम्। श्री सती मातृश्वराष्टकम्। श्रीमङ्गला परमा श्री सतीश्वरी च नर्मदा श्रीनर्मदेश्वरत्रैव लोकं पुरञ्चले स्थिता। सतीश्वरात्र सदैव ज्योतिरालोकवस्थितः साक्षान्नर्मदयात्रैव मिलिता आसीन्ममाग्रतः। नितिष्ठत्यत्रम्बास्वरूपेयं नर्मदात्मचिरन्तनी तीर्जगदृष्ट्या कृपया तस्याश्च आश्चर्यवदाशिषं। माता मामि वसन्तान् सुखाय जीवदायिनी मातृहन्ता अहं चात्र स्मरामि तदामृततां। त्रिविधदुःखनाशग्नि त्रिपुरसुखदायिनी त्रिलोकज्योतिषोभेयं त्र्यम्बकेश्वरभामिनी। स्वजीवनं भवेद्वा न चिन्ता मास्तु प्रभो मम स्वयं जातिभवदंसि मातृकृपा यदि मयि। रामकृष्ण हरि प्राण चिरबुद्धेश्वराश्रय राजलक्ष्मी चिरागर्भे नर्मदा कृपयास्म्यहं। साक्षाद् अष्टकमिदं मे पतिपत्नी सुखाय वै दाम्पत्यजीवनसौख्यास्त्वीश्वरी समर्पणम्। केशलाल सुभाषिता। के सन्ति जगति प्रेम भक्तिरूपाश्रिता प्रिया केचित् प्रेम्णा तथा भक्त्या कुर्वन्ति सस्य भजनं। शतसहस्रलक्षेषु केचिच्चितिकरूपिणा शक्यन्ते सन्तसेवया मात्मीयभावरक्षिणा। लाभालाभो विना मत्या सन्तात्मना चलन्नहं लोटागावेति सद्ग्रामे नर्मदा कृपया गत। लक्ष्मीर्मे गर्भवासिन्या करोति सर्वदाशिषं लब्ध्वा पयोऽमृतमदि कादस्यं च विशेषत। सुभाषिता मधुरवाक् नेत्रलभे अहमतुलं सुभाषणाम साधुश्च साधुवान्यापि सुसुखी। भारतमध्यभूभगे भाति माता सुनर्मदा भ्रातृभग्नि प्रिया प्रीत्या आत्मसत्कारेण जीविता। षड्गुणी स्वस्ति सारथं मानवक्षुधतामतिं सम्यग् विज्ञाय कुर्वन्ति चान्नदानस्य सत्कृतिं। तावदस्ति मम प्राण चिरं सर्वजनहिते तारयितुं च तत्क्लेशं भजन्ति विभुमहरः। अथ जगन्नाथाष्टकम्। कदाचित् काळन्दी तटविपिन सङ्गीतकरवो मुदा वीरी नारी बदन कमला स्वादु मधुप रमा शम्भुर्ब्रह्मा अमरपतिगणेशार्चितपदो जगन्नाथ स्वामी नयनपथगामी भवतु मे। भुजे सवेणु शिरसि शिखिपीच्छङ्कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधत सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथ स्वामी नयनपथगामी भवतु मे। महाम्बोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादन्त सहजवळभद्रेण बलिना सुभद्रा मध्यस्थ सकलसुरसेवावसरदो जगन्नाथ स्वामी नयनपथगामी भवतु मे। कृपापारावार सजलजलदा श्रेणिरुचिरो रमावाणी राम स्फुरदमलपद्मोद्भवमुखी सुरेन्द्रिराराध्य श्रुतिगणशिखा गीतचरितो जगन्नाथ स्वामी नयनपथगामी भवतु मे। रथारूढ गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य दयासिन्धुर्बन्धु सकलजगतां सिन्धुसुतया जगन्नाथ स्वामी नयनपथगामी भवतु मे। परं ब्रह्मा पीडा कुवलयदलोत्पुलनयनो निवासी नीलाद्रो निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसुखो जगन्नाथ स्वामी नयनपथगामी भवतु मे। न वैया प्रार्थिं राज्यं न च कनकता भोगविभवं न याचेऽहं रम्यं निखिलजनकाम्यं वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथ स्वामी नयनपथगामी भवतु मे। हरतं संसारं द्रुततरमसारं सुरपति हरतं पापानं विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथ स्वामी नयनपथगामी भवतु मे। इति श्रीमत् परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत् पूज्यपाद शिष्य श्रीमत् शंकर भगवत कृतौ श्री जगन्नाथाष्टकं सम्पूर्णं। श्रीगणेन गणनाथाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चन सन्निभं लम्बोदरं विशालाख्यं वन्देऽहं गणनायकं मौञ्जिकृष्णाजिनाधारं नागयज्ञोपवीतीनं बालेन्दुसुकालामूलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मात्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्ग चित्रमालाविभूषितं चित्ररूपाधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकौ मूषक उत्तममारुह्य देवासुरमहाहवे युद्धकामं महावीर्य वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धिविद्याधरी सदा स्यूमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं जपटे सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्याबन्धनवान् भवेत्। इति श्रीगणनायकाष्टकं सम्पूर्णम्। हरि ओम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृता किल विभूतिरपङ्गलीला मङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधते वदने मुरारे प्रेमात्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्वलेज शामे श्रीं सुसागरशम्भवाय विश्वामरेन्द्रपदवीभ्रमदानदैक्य मानन्दहेतुरधिकं रवीर्विशोऽपि ईशानिषीदतु मयि क्षणमीक्षणाद मिन्देवरोदरसहोदरमिन्दिराय आमीलिताख्यमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरास्थितकनीनिगपद्मनेत्रं भूतिर्भवेन्मम भुजङ्गशयङ्गनाय बाह्वन्तरे मधुजितार्षितकौस्तिबीज हारावलीव हरिनीलमयी विभाति कामाप्रदा भगवतोऽपि कटाख्यमाला कल्याणमा भवतु मे कमलालयाय कालाम्बुदालिललितोरसिकैशवारे धाराधरे स्फुरति जातडिजङ्गनेव मातुः समस्तजगतं महनीयमु भद्राणि मे दिशो भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्प्रभावान् मङ्गल्यभाजमुजुमाथिनि मन्मनेन मज्जामन्थरमीक्षणार्धं मन्दालसञ्चमकरालय कन्यकाय दद्यादयानुभवनो द्रविणम्बुदार मस्मिन् किञ्चन विहङ्गशिशो विशान्य दुष्कर्मघर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनम्बुवाह इष्टाविशिष्टमतयोऽपि जया जयाद् दृष्ट्या द्विविनमवदं सुलभं लभन्ते दृष्टिप्रभूतकमलोदरदीप्तिरिष्ट पुष्टिं कृषिष्ट मम पुष्करविष्टराय गिरिजेवतेति गरुडाधुतसुन्दरीति शाकम्भरीशेखरवल्लभेति सृष्टिस्थितिप्रलकीलसंस्थिताय तस्यै नमस्त्रिभुवनेकगुरुस्तरुणि श्रुति नमस्वकर्मफलप्रसूति रति नमस्त्रमणीयगुणार्णवाय शक्ते नमस्तपत्रनिकेतनाय पुष्टि नमस्तु पुरुषोत्तमवल्लभाय नमस्तु नालिकनिवाननाय नमस्तु दुगुदुजन्मभूते नमस्तु सोमामृतसुधराय नमस्तु नारायणवल्लभाय सम्पत्कलेन्द्रियन्दनानि सम्प्रदानं मामे यत्कटकसमुपासनाविधिः जपकसन्दनमनिशिष्टं मदर्भुतमदे प्रातर्नमामि जगतं जननिमशेषलोकनाथ गृहिणिमं कमले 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 वेतं करुणापुरतरङ्गद्रपङ्गवलोकमां किञ्चन प्रथम कृतनजस्तु वन्दे स्तुतिगुरुमौवीराण्णवां त्रयीमयि त्रिभुवनरमं गुणैकगुरुतरभाजवाजनं भवन्ति ते भव्यबुधवाद सुवर्णधनं इति श्रीमत्शङ्कराचार्यगणधरसम्पन्नं श्रीगुरुचरणानं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरुसाक्षात् तस्मै श्रीगुरवे नमः। शङ्कर शङ्करात्मने नमो नमः। श्रीगुरुचंग शङ्कराचार्य नमः। आदि शङ्कराचार्य नमो नमः। श्रीहरिनारायण नमो नमः। ओम गम्भीरमाणरवातां नृसिंह भद्रमतमुत्रमय सत्यं नृसिंह सत्यं महालक्ष्मी नमस्ते। ओम श्री लक्ष्मी सिंह नमो। ओम श्री लक्ष्मी सिंह नमो। ओम श्री लक्ष्मी सिंह नमो नमः। हरि ओं गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। गणनाथाय नमो नमः। ओम श्री गुरु चरण सरोज राजा निज मन मुकुर सुधारी वरनो रघुवर विमल जगबल हनुमते नमो हनुमते नमो हनुमते नमो नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्युर्मुख्यमां नमः नर्मदाबुद्धेश्वराय नमः नर्मदाबुद्धेश्वराय नमः नर्मदा केदारेश्वराय नमः नर्मदा विश्वेश्वराय नमः नर्मदा सोमेश्वराय नमः नर्मदा त्र्यंबकेश्वराय नमः नर्मदा भीमशंकराय नमः नर्मदा कृष्णेश्वराय नमः नर्मदा ओंकारेश्वराय नमः नर्मदा महाकालेश्वराय नमः नर्मदा बैद्यनाथ नमः नर्मदा मल्लिकार्जुनाय नमः नर्मदा रामेश्वराय नमः नर्मदाय लिंगराजाय नमः नर्मदा लोकनाथाय नमः नर्मदा ईशानेश्वराय नमः नर्मदा संडेश्वराय नमः नर्मदा गोकर्णेश्वराय नमः नर्मदा ब्रह्मेश्वराय नमः नर्मदा कपिलेश्वराय नमः नर्मदा गुप्तेश्वराय नमः नर्मदा डिण्डोरिस्थ ईश्वराय नमः। नर्मदा लट्टगाण्डस्थ ईश्वराय नमो नमः। नमो नर्मदा गंगाधराय नमः। हर हर गंगे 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 हर हर गंगे। ओम नमो नर्मदा विश्वशांतिकारकाय नमो नमः। ओम गंभीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। ओम नृसिंहाय नमो नमो नृसिंहाय नमो नमो नृसिंहाय नमो नमः। ओम नमः भगवते बालन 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 नारायण नमो नमः। ओम राम रामाय नमः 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 राम रामाय नमः। ओम राम रामाय नमः राम रामाय नमः राम रामाय नमः राम रामाय नमः। क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमः। क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो गायत्री देवी नमो नमः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु गंगा प्रवास एतानि पुण्यतीर्थानि देवस्नानगुण गंगादि सप्तमातृका दिव्य नमो गंगादि सप्तमातृका दिव्य नमो नमः। ओम दुम दुर्गाय नमः दुम दुर्गाय नमः दुम दुर्गाय नमः। कर्णधाराय नमः कर्णधाराय नमः कर्णधाराय नमः कर्णधाराय नमो नमः। ओम पावकान सरस्वती वाजिबी वाजम जग्गुण जावसु सरस्वती नमो नमः। या कुन्देन्दु तुषारहार वळा या शुभ्रवस्त्रं या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत संग्रह प्रभृतिभिः सदा वन्दिता सा मां पाद सरस्वती निःशेषजाड्यम सरस्वती नमो नमः। हरि ओम सिंह सीताय नमः सिंह सीताय नमः रंग राधाय नमः रंग राधाय नमः रंग राधाय नमः। ओम संताकारं भुजंगशयनं पद्मनाभं श्रीशं विश्वाधारं गंगसुमेघं लक्ष्मीकान्तं कमलनयनं योगिर्विधानं गम्यं वंदे विष्णुं सर्वलोकं नीलाचलनिवासं नित्याय परमात्मने बलभद्र जगन्नाथ नमो नमः। श्री कृष्ण गोविंद हरि मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। नमस्ते महामे श्रीपीठे सुपूज्यते संगदास्ते महालक्ष्मी नमस्ते। नमस्ते गौडारूढ कोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते। श्री कृष्ण गोविंद हरि मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। तमेव माता पिता तमेव तमेव बंधु तमेव तमेव विद्या द्रवणं तमेव तमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्। ओम श्री गुरुचरणाभ्यां नमो नमः। हरि ओम। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे पितृपुरुष समागत सुरसपुण्यं वैकुण्ठपुण्यगच्छन्तं श्री गुरुचरणाभ्यां नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरुचक्रं तस्मै श्री गुरवे नमो नमः। सर्वेषां मङ्गलं सर्वे सुखेन तिष्ठन्तु सर्वेषां मङ्गलं भवतु। श्री हरिनारायण नमो नमः। मम जेषां मनसि प्रेमात्मक दुश्चिन्ता अस्ति एतस्य दुश्चिन्तयाः यथा समाप्तिर्भवति एवं कुरु। यदि ह्यः रात्रौ अहं महिला आसं तर्हि नूनम् अहं दर्शिता आसीत् आसं यः साधुरूपेण मिलितः आसीत् तस्य मानसिकविकृतिः मया रात्रौ परिज्ञातम्। तद्वत् मानसिकविकृतेः यथा साम्यतां भवति तथैवं कुरु प्रभु। श्री हरिनारायण नमो नमः। श्री कृष्ण गोविंद हरे मुरारे नाथ नारायण वासुदेव। श्री हरिनारायण नमस्ते गरुडारूढ कोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। नमो नारायण नमस्ते गरुडारूढ कोळासुर भयंकरी सर्व पाप महालक्ष्मी नमस्ते। नमो नारायण नमो नमः।